ॐ श्री परमात्मने नमः। देवान् भावयतानेन ते देवा भावयन्तु परस्परं भावयन्तः श्रेयः परम् अवाप्स्यात्। इष्टान् भोगानि वो देवा दास्यन्ते यज्भाविता परिदत्तान् प्रदायिभ्यो यो भुङ्क्ते स्तेन एव स। यज्ञशिष्टास्य सन्तो मुच्यन्ते सर्वकिल्बिषै भुञ्जते ते तु पापा ये पञ्चतात्मकारणात्। अन्नात् भवन्ति भूतानि पर्जन्यादन्तसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। अस्मात् सर्वगतं ब्रह्म नित्यं यज्ञ प्रतिष्ठितम्। एवं प्रवृत्तिं चक्रं नानुवर्तयति हयः। अघायोरिन्द्रियारामो मोघं पार्थ स जीवति। यस्मात् मरतिरेव स्यात् आत्मतृप्तश्च मानवः। आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो नाकृतेन हि कश्चन न चास्य सर्वभूतेषु कश्चिदर्थमुपाश्रयः। तस्मात् सततं कायं कर्म समाचर। अस्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। कर्मणैव संसिद्धिम् आस्थिता जनकादयः। लोकसङ्ग्रामे वापि सम्पश्यन् कर्तुमर्हसि इति गीतापाठः।